स्वर्गस्य लोकस्य प्रज्ञाच्ये न वै मनुष्यस्य स्वर्गं लोकमञ्जसा वेद अस्तु वै स्वर्गं लोकमञ्जसा वेद यदुद्गतोद्गायेत् यथा क्षेत्रज्ञान्येन पथा प्रतिपादयेत् तादृक्तदे उद्गातारमपरुध्या अश्वमुद्गीथाय वृणीते यथा क्षेत्रज्ञाञ्जसा नयति एवमेवैनमश्वस्वर्गं लोकमञ्जसा नयति पुच्छमन्वारभन्दे स्वर्गस्य लोकस्य समष्ट्यै हिङ्करोति सामैवागः हिङ्करोति उद्गीत एवास्यसः बडवा उपरुन्धन्ति मिथुनत्वाय प्रजाचि अथो यथोपघातार उपगायन्ति तादृगेव तदु उपगाधेदश्वमेध्यैत्याः प्रजापत्यो वा स्वः प्रजापतिर्गेधः उद्गेधमेवावरुन्धे अथोर्क्षामयोरेव प्रतिष्ठति हिरण्येनोपाकरोति ज्योतिर्वै हिरण्यम् ज्योतिरेव मुखतो दधाति यजमाने च प्रजासु च अथो हिरण्य ज्योतिरेव यजमानस्य वर्गं लोकमेति शतमानं भवति शतायुः पुरुषश्चेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ॐ।